इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्रतल्यनुचिति स तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्मात्तान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स। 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 सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्यः यद्विश्वारामिला प्रभात भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं रं सुंदर शरीर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित बपु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं श्वेतरहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं मलमूत्रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं अतुलबल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं श्वेतरक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं सम चतुः विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं वज्र ऋषभ नारद सहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं स्वीक्षता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं कबलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं चतुर्दश पूर्वित बुद्धिरिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टांग महानिमित्त बुद्धिरिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं प्रज्ञा श्रवण बुद्धिरिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं प्रत्येक बुद्धिरिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं बाधित बुद्धिरिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अणिमा विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं महिमा विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं लघिमा विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं गरिमा विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं प्राप्ति विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं पराक्रम विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं रं ईशत् विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं भाष्यत् विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अप्रतिघात विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं अंतर्ध्यान विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं कामरूप विक्रियारिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं नवस्थलगामी चाणिद्दिक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं जलचारण क्रियानिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ॐ ह्रीं रं जंघाचारण क्रियानिद्युक् श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। बदलने उनको भेज दें आगे। पुष्पत्र चारण उद्योग श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ॐ ह्रीं हरं अग्निधूम चाणिद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं मेघधारा चारण क्रियानिद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं तन्तु चाणिद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं ज्योतिषारण श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं मरुच्चारण क्रियानिद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं उग्रतपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं दीप्ततपृद्युक्त श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं तप्ततपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं महातपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं घोर तपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं घोर पराक्रम तपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं अघोर ब्रह्मचर्य तपृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं मनवचनकाय त्रियुग् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं आमूर्ष औषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलन समांति ॐ स्वाहा। ह्रीं हरं छलौषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं जल्लौषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं मल्लौषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। जलन समांति स्वाहा। ॐ ह्रीं हरं विप्रस औषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं सर्व औषधियुक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। ॐ ह्रीं हरं मुख निर्विसृद्युक् श्री मुनिश्वेतनाथ जिनेन्द्राय नमः। समांति स्वाहा। एवं अस्माकं कार्यसिद्धार्थं सर्वगुणार्थं सर्वविघ्न सर्वनिवारणार्थं सर्व भगवत अचर सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान श्याम जी, श्रीमती इंदु जी, महावीर जी, श्रीमती आशा जी, प्रतीक जी, श्रीमती मेघा जी, रोहन जी, श्रीमती महिमा जी, श्री ऋषभ जी, श्वेता जी, महिका जी, वर्णिका जी, हिरांश जी, उदयपुर निवासना पूरे परिवार के लिए सुख शांति समृद्धि आरोग्यता की मंगल विश्वकामना श्रेष्ठ श्रीमती दीप्ति जी, श्रीमती प्रभा जी, श्रीमती रमन जी, अक्षत जी, अंकुश जी, रुचिका जी, विवेक जी, ख्याति जी, समक्ष सक्षम जी, गौतम जी, रितु जी, सार्थक जी, भावनिक जी, आकृति जी, समस्त दिल्ली परिवार की शुभकामना। श्रेष्ठी प्रदीप जैन अहमदाबाद स्वास्थ्यार्थम समस्त प्रकार की विघ्न बाधा निवार्थम प्रदीप जी के स्वास्थ्य लाभ की बहुत बहुत मंगलमय शुभकामना। इंजीनियर प्रत्युष जी, मंजुला जी, प्रांजल जी, प्राजेश जी, रायपुर निवासना पूरे परिवार शुभकामना। श्रेष्ठी प्रभाचंद जी, श्रीमती चंद्रकला जी, प्रभाचंद जी, आरोग्यार्थम स्वास्थ्य समस्त प्रकार की विघ्न बाधा निवार्थम रवि जी, नीलम जी, विवेक जी, रचना जी, आदिश जी, समस्त छाबड़ा दूधू निवासना सुरेंद्र कुमार जी, कमलेश जी, मनोज जी, नंदिता जी, नीलेश जी, सुमन जी, नितिन जी, वर्षा जी, शिवांगी जी, माही जी, सुब्रत जी, अक्षय जी, ग्वालियर निवासना और गौरव जी, अंकित जी, समस्त परिवार दिल्ली निवासना अजय कुमार जी, दीपान जी, अम्मा अभाना निवासना पूरे परिवार कंकु देवी जी, बीना देवी जी, पत्नी सुदर्शन जी, मेघावत, समस्त परिवार खांदू कॉलोनी बांसवाड़ा निवासना दर्शन जी जैन, दयाचंद जैन, सुनील जैन, संदीप जैन, अभिलाषा जैन, करीला सागर के लिए मंगल शुभकामना। अजीत कुमार जी, अनीता जी, प्रतीक जी, प्रदीप जी, आस्था जी, सीमा जी, पुष्कर रोड अजमेर के लिए मंगल शुभकामना। अरहन जी के जन्मदिन की मंगलमय शुभकामना। गुरुग्राम हरियाणा निवासना श्रेष्ठ श्रीमान कांता जी, त्रिलोकचंद जी, अशोक कुमार जी, गंगवाल परिवार भीलवाड़ा के लिए मंगलमय शुभकामना। अरहंत जी को जन्मदिन की बहुत बहुत पूजा प्रिया जी का समस्त गुरुग्राम शुभकामना। वैभव जी के जन्मदिन की मंगल श्री सुरेश संजी जैन, उर्मिला जैन, समस्त परिवार कीर्तपुर रोड बिजनौर निवास परियोजना सुनील कुमार जी, मुकेश जी, दीपक जी, गौरव जी, असद जी, विविध जी, अभिनव जी, कुलदीप जी, मेघान जी, व्यापार परिवार अजमेर व्यापार रोड के लिए मंगलमय शुभकामना। समस्त अंधारा परिवार की शुभकामना। श्री हंते भट्टारक पाद में प्रसादा सद्धर्म श्री बलायु आरोग्येश्वर विवृद्धिरस्तु सद्धर्म सस्य परस्वर्ग प्रसंतुना। ओम ऋषवाद श्री वर्धमान पर्यंत चतुर्विंशति अरहंत भगवंता सर्वज्ञ परमंगल नाम दया। समस्त शांतिहारा परिवार मुत्र सिद्धिं तन्वन्तु सद्धर्म कार्य च सिद्धिं प्रच्छन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत् मासितंकराय श्रीमद् रत्नतिरुभाय दिव्य तेजमूर्ते प्रभा मंडल मंडिताय द्वादश गण सहिताय अनंत चतुष्टय सहिताय समस्रण केवल ज्ञान लक्ष्य सुविताय अष्टदोषरिताय षट्चत्वारि गुण संयुक्ताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोकमय व्याप्त अनंत संसार चक्र परिमर्दन अनंत ज्ञान दर्शन सुखदाय त्रिलोक शंकराय सत्य ज्ञानाय ब्रह्मणित भरत फणा मंडल मंडिताय ऋषि हारिका श्रावक श्राविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घाती कर्म शंकराय अस्माकं श्रावक श्रेष्ठ श्रीमान श्याम जी, श्रीमती इंदु जी, महावीर जी, आशा जी, प्रतीक जी, मेघा जी, रोहन जी, महिमा जी, ऋषभ जी, श्वेता जी, महिका जी, वर्णिका जी, हिरान जी, उदयपुर परिवार के लिए सुख शांति समृद्धि आरोग्यता की मंगला श्रीमती दीप्ति जी, प्रभा जी, श्रीमती रमन जी, अक्षय जी, अंकुश जी, रुचिका जी, ऋतु जी, विवेक जी, सार्थक जी, ख्याति जी, भावनिक जी, आकृति सक्षम जी, गौतम जी, दिल्ली परिवार के लिए मंगल प्रदीप जैन अहमदाबाद स्वास्थ्य लाभार्थम समस्त प्रकार की विघ्न बाधा निवार्थम प्रतीक जी के लिए बहुत बहुत मंगल अहमदाबाद निवासना इंजीनियर प्रतोष जी, मंजुला जी, प्रांजल जी, प्रजेश जी, रायपुर परिवार के शुभकामना। श्रेष्ठ प्रभाचंद जी आरोग्यार्थम स्वास्थ्य लाभार्थम श्रीमती चंद्रकला जी, रवि जी, नीलम जी, विवेक जी, रचना जी, आदिश जी, सम्यक जी, बाकलीवाल परिवार के लिए मंगल श्रेष्ठ श्रीमती लता जी जैन। शैलेश जी, शिखा जी, आस्था जी, हंसिका जी, मंडला परिवार के लिए मंगल शुभ। भंवरलाल जी, रतनबाई जी, रमेश जी, कमला जी, परेश जी, पद्मा जी, महावीर जी, अरहम जी, आरती जी, अहमदाबाद परिवार शुभकामना। श्रेष्ठ थावरचंद जी, शांता जी, किशनलाल, सुबह जी, मोहित जी, विशेष जी, मीरीना जी, अहमदाबाद परिवार शुभकामना। श्रेष्ठ अशोक कुमार जी, श्रीमती साधना जी, शशांक जी, अवनी जी, नैन्सी जी, मोक्ष जी, अंतस जी, अंतस के विवाह हेतु मंगलमय शुभकामना। जबलपुर निवास श्रीमती संध्या जी, अंकित जी, आकांक्षा जी, अक्षिता जी, अर्पित जी, प्राची जी, अंश जी, लखनऊ परिवार के लिए शुभकामना। श्रेष्ठ जयप्रकाश जी, श्रीमती निर्मला जी, राखी जी, मीतू जी, रितु जी, अलवर निवास मंगलम सिटी परिवार के लिए मंगल। समस्त तीर्थरक्षक, समस्त गौरक्षक परिवार के लिए मंगल। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना। किसी परिवार के रोगी दुखी किसी प्रकार से कष्ट में शीघ्र साथ लाभ की मंगल से। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांतर देखते हैं उन समस्त परिवार के लिए मंगल शुभकामना। व्याधिम घनंतो, व्याधिम घनंतो, व्याधिम घनंतो। सृजन विश्वकास्माकम शिव का नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दुष्कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथ शांति कराय, सर्व विघ्न प्रनाशनाय, सर्वगोपत्य विनाशनाय, सर्पर्क छत्रभद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम राम ह्रीम ह्रूम ह्रम ह्रा नमः। मम सर्व विघ्न शांतिम कुरु कुरु मस तुष्टिम कुरु कुरु मस पुष्टिम कुरु कुरु स्वाहा। मम कामम किंचनमने, कामम किंचनमने, कामम किंचनमने, क्रोधम पापम एरम च किंचनमने, अग्नि वायु भयम किंचनमने, सर्व शत्रु विघ्नम किंचनमने, सर्वोपसर्गम किंचनमने, सर्व विघ्नम किंचनमने, सर्व राजभयम किंचनमने, सर्व चोर दुष्ट भयम किंचनमने, सर्व रसिक सिंहादि भयम किंचनमने, सर्व ग्रह भयम किंचनमने, सर्व दोष व्याधिम डामरम च किंचनमने, सर्व परिमंत्रम किंचनमने, सर्व आत्मघातम परघातम च किंचनमने, सर्व शूल रोगम कुक्षि रोगम अक्षि रोगम शिरो रोगम जर रोगम हृदय रोगम मधु रोगम can रोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम च किंचनमने, सर्व नरमारे किंचनमने, सर्व रजस्सुगो महिष्मारे किंचनमने, सर्वासिधान विचतो गोल पत्र पुष्प फल मारे किंचनमने, सर्व अष्टमारे किंचनमने, सर्व क्रूर वैताल साकनी डाकनी भयाने किंचनमने, सर्व वेदनीयम किंचनमने, सर्व मोहनीयम किंचनमने, सर्व असमारे किंचनमने, अस्माकं श्रावक श्रेष्ठ श्रीमान श्याम जी, श्रीमती इंदु जी, महावीर जी, आशा जी, प्रतीक जी, मेघा जी, रोहन जी, महिमा जी, ऋषभ जी, श्वेता जी, महका जी, वर्णिका जी, हिरांश जी, उदयपुर परिवार के लिए बहुत बहुत मंगल शुभकामना। प्रदीप जी अहमदाबाद स्वास्थ्य लाभार्थम समस्त प्रकार की विघ्न निवारणार्थम समस्त प्रकार के रोग निवारणार्थम प्रदीप जी के लिए बहुत बहुत शुभकामना। श्रीमती दीप्ति जी, प्रभा जी, श्रीमती रमन जी, अक्षत जी, अंकुश जी, रुचिका जी, ऋतु जी, बेबिक जी, सार्थक जी, ख्याति जी, मानविक जी, आकृति सक्षम जी, गौतम जी, दिल्ली परिवार के लिए बहुत बहुत मंगल शुभकामना। श्रेष्ठ जयप्रकाश जी, श्रीमती निर्मल जी, राखी जी, मितु जी, ऋतु जी, मंगलम सिटी अलवर के लिए शुभकामना। श्रेष्ठ अशोक कुमार जी, श्रीमती साधना सत्संग जी, अवनी जी, नैन्सी जी, मोक्ष जी, अंतस जी के लिए बहुत बहुत मंगलमय कामना। जबलपुर निवासना श्रेष्ठ श्रीमती संध्या जी, अंकित जी, आकांक्षा जी, अक्षिता जी, अर्पित जी, प्राची जी, अंश जी, लखनऊ परिवार के लिए भी बहुत बहुत मंगलमय शुभकामना। समस्त तीर्थरक्षक गोरक्षक विधानकर्ता परिवार के लिए शुभकामना। अशुभ कर्जन दुखानी, अशुभ कर्जन दुखानी, अशुभ कर्जन दुखानी, दुष्टन कृतान मंत्र तंत्र दृष्टि मिष्टि छल क्षुद्र दोषान सर्व दुष्ट देव दाना भीन नह सिंह अग्निकृत दोषान सराष्ट्रकुली नागजनित विजयानि स्थावर जंगम वृश्चिक सर्पादि कृत दोषान श्रीहट कुत के दोषान शत्रुमाटन विद्वेषन मोहन वशीकरण दोषान असभ्य श्री दिगंबर जन ज्ञानोदिति छितनाली अस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निवारकानां सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो भल्य सौरवी शांति पूर्व पूर्व सर्जीवानंद सर्जनानंद सर्वव्यानंद सर्वगोकुलानंद राजानंद ग्राम नगर खेट करवट मट्ट पत्तानंद संभानंद सर्वानंदनम कुरु स्वाहा। यस् सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यंचरुगं सस्त्रेस्तु विधेयते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं समस्त शांतिहरा परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बलायु आरोग्यैश्वर अभिवृद्धिरस्तु आयुर्वल्ली विलासम सकल सुख फलदल्पम धीरम वीरम सर्वचित कीर्तिम शुद्धिम वृद्धिम समृद्धि प्रतिदुच्चै प्रतापम कांतिम शांति समाधि वृद्धता जगताम उत्तमाम शांतिधारा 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 संपूजकानां प्रतिपालकानां तेन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र। ऐसे दिवस पर आज हम सब संत श्रमणी आचार्य गुरुवर श्री विद्यासागर जी महाराज को भावांजलि विद्यांजलि के साथ नमोस्तु करते हुए आज दीक्षा दिवस पर उनकी महापूजा कर रहे हैं। ज्ञानोदिति क्षेत्र परिवार संत श्रमणी आचार्य भगवंत के चरणों में बारंबार नमोस्तु करता है, नमोस्तु करता है और नमोस्तु करते भावना करते भगवान जिस तरह आपने रत्नात्रय धारण करके अपने जीवन का कल्याण किया, हम सब भी अपने जीवन को रत्नात्रयमय बना करके और पूर्ण समाधि पूर्ण अपने जीवन को पूर्ण करें और हम भी शीघ्र अतिशीघ्र आपकी तरह मोक्ष के इस द्वार की ओर बढ़ें। जिस तरह आपने इस रत्नात्रय को प्राप्त कर मोक्ष मार्ग प्रशस्त किया था, हम सबको आशीष प्रदान करें। ऐसे संत श्रवणी आचार्य भगवान गुरुवर श्री विद्यासागर जी के चरणों में नमोस्तु। श्री जी के चरणों में हम झुका रहे अपना माथा, जिनके जीवन की हर चर्या। बन पड़ी स्वयं ही नवगाथा। जैनागमिका वही सुधा कलश जो विकिराते हैं गले गले, जिनके दर्शन को पा करके खिलती मुरझाई हृदय कले। ओम ह्रूं श्री अष्टोत्तर शताचार्य संत श्रोमणी आचार्य भगवंत गुरुवर्षि विद्यासागर मुनीन्द्राय अत्र अवतर अवतर शंभुषिटाहवनं जय हो जय जय। ओम ह्रूं श्री अष्टोत्तर शताचार्य संत श्रोमणी आचार्य गुरुवर्षि विद्यासागर मुनि अत्र तिष्ठ तिष्ठ ठाठा स्थापनं जय। ओम ह्रूं श्री अष्टोत्तर शताचार्य संत श्रोमणी आचार्य गुरुवर्षि विद्यासागर जी महामुनीन्द्राय अत्र मम सन्नितो भव भव सट् सन्निधीकरणं परिपुष्पांजलि क्षिपामि। विद्या पधारे स्वामी मोरे अंगनारे। क्रोध अनल में जल जल कर अपना सर्वस्व लुटाया है, निज शांत स्वरूप न जान सका जीवन भर इसे बुलाया है। चंदन सम शीतल तापमान अवसरण तुम्हारी आया हूँ, संसार ताप मिट जाए मेरा चंदन बंधन को लाया हूँ। ओम ह्रूं श्री अष्टोत्तर शताचार्य संत श्रमणी आचार्य गुरु विद्या समझ भवाता विनाश संसारता विनाश नहीं चंद्रम निरपामति स्वाहा। मीठे रस से भारो रे गुरु वाणी लागे, अजिन वाणी लागे, मन प्यारो प्यारो गुरुवर जी के वाणी लागे। हो मीठे रस से भारो रे गुरु वाणी लागे, अजिन वाणी लागे, मन प्यारो प्यारो गुरुवर जी के वाणी लागे। हो मन प्यारो प्यारो गुरुवर जी के वाणी लागे। जड़ को ना मैंने जड़ समझा नहीं, अक्षय निधि को पहचाना, अपने तो केवल सपने थे भ्रम और जगत का भटकाना। चरणों में अर्पित अक्षत है अक्षय पद मुझको मिल जावे, तब ज्ञान अरुण के किरणों से यह हृदय कमल भी खिल जाए। ओम ह्रूं श्री अष्टोत्तर शताचार्य संत श्रोमणी आचार्य गुरुवर श्री विद्यासागर जी महामुनीन्द्राय मम अक्षय पद प्राप्ताय अक्षतान निरपामते स्वाहा। श्रीमती माँ तेरा लाला कितना भोला भाला है, केवल भक्ति में रम जाना, भावों की निर्मल सरता में अवगाहन करने आया हूँ, मेरा सारा दुख दर्द हर यह अर्घ वेदने लाया हो। हे तपो मूर्त हे आराधन हे योगीश्वर हे महासंग, यह अरुण काम नाम देख सके युग युग तक आगामी वसंत। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।